अस्मद्गुरुभ्यो नमः। हरिः ओम्। यच्छन्दसां वृषभो अस्मद्गुरुभ्यो नमः। हरिः ओम्। यश्छन्दसां वृषभो विश्वरूपः छन्दोऽव्योऽद्यमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारिणो भूयासम् शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविष्टुवम् श्रुतं मे गोपाय अत पुरुषो ह वै नारायणो कामयत प्रजा सृजेयेति वै नारायणो कामयत प्रजा सृजेयेति पुरुषो वै नारायणो कामयत प्रजा सृजेयेति नारायणात् प्राणो जायते नारायणात् प्राणो जायते नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च मनः सर्वेन्द्रियाणि च मनः सर्वेन्द्रियाणि च तं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी तं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी तं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् ब्रह्मा जायते नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणात् रुद्रो जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणादिन्द्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतय प्रजायन्ते नारायणात् प्रजापतय प्रजायन्ते नारायणात् प्रजापतय प्रजायन्ते नारायणात् द्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसि नारायणात् द्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागंसि नारायणात् द्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागंसि नारायणादेव समुत्पद्यन्ते नारायणादेव समुत्पद्यन्ते नारायणादेव समुत्पद्यन्ते नारायणे प्रलीयन्ते नारायणे प्रलीयन्ते नारायणे प्रलीयन्ते नारायणे प्रवर्तन्ते नारायणे प्रवर्तन्ते नारायणे प्रवर्तन्ते ॐ अथ नित्यो नारायणः अथ नित्यो नारायणः ब्रह्मा नारायणः ब्रह्मा नारायणः
ब्रह्मा नारायणः शिवश्च नारायणः शिवश्च नारायणः शिवस्य नारायणः शक्रश्च नारायणः शक्रश्च नारायणः शक्रश्च नारायणः द्यावा पृथिव्यौ च नारायणः पृथिव्यो च नारायणः पृथिव्यो च नारायणः कालश्च नारायणः कालश्च नारायणः कालश्च नारायणः दिशश्च नारायणः दिशश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः ऊर्ध्वश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अधश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः अन्तर्बहिश्च नारायणः கீழே வச்சுக்க புஸ்தகம் अन्तर्बहिश्च नारायणः hold it properly. नारायण ये वेदगं सर्वम् नारायण ये वेदगं सर्वम् नारायण ये वेदगं सर्वम् यद्भूतं यच्च भव्यम् यद्भूतं यच्च भव्यम् यद्भूतं यच्च भव्यम् निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् न द्वितीयोऽस्ति कश्चित् न द्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति विष्णुरेव भवति स विष्णुरेव भवति ओमित्यग्रह स विष्णुरेव भवति स विष्णुरेव भवति ओमित्यग्रे व्याहरेत् ओमित्यग्रे व्याहरेत् नम इति पश्चात् नम इति पश्चात् नम इति पश्चात् नारायणायेत्युपरिष्टात् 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 ओमित्येकाक्षरम् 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 नम इति द्वे अक्षरे नम इति द्वे अक्षरे नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि नारायणायेति पञ्चाक्षराणि नारायणायेति पञ्चाक्षराणि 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 एतद्वै नारायणस्याष्टाक्षरं पदम् एतद्वै नारायणस्याष्टाक्षरं पदम् एतद्वै नारायणस्याष्टाक्षरं पदम् यो ह वै नारायणस्याष्टाक्षरं पदमध्येति यो ह वै नारायणस्याष्टाक्षरम् नारायणस्याष्टाक्षरं पदमध्येति यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनपब्रवः सर्वमायुरेति
सर्वमायुरेति सर्वमायुरेति विन्दते प्रजापत्यगं रायस्पोषं गौपत्यम् विन्दते प्राजापत्यगं रायुस्पोषं गौपत्यम् विन्दते प्राजापत्यगं रायुस्पोषं गौपत्यम् ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति य एवं वेद मेद सुगुणः वेद य एवं वेद प्रत्यगानन्दं ब्रह्म पुरुषं प्रणवस्वरूपम् प्रत्यगानन्दं ब्रह्म पुरुषं प्रणवस्वरूपम् प्रत्यगानन्दं ब्रह्म पुरुषं प्रणवस्वरूपम् अकार उकार मकार इति अकार उकार मकार इति अकार उकार मकार इति अनेकधा समभरत्तदे तदोमिति तानेकदा समभरत्तेतदोमिति तानेकदा समभरत्तेतदोमिति भ्रमक्त्वा मुच्यते योगी जन्म संसार बन्धनात् मुच्यते योगी जन्म संसार बन्धनात् यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात् ॐ नमो नारायणायेति मन्त्रोपासका ॐ नमो नारायणायेति मन्त्रोपासकः ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठ भुवन लोकं गमिष्यति वैकुण्ठभुवनं लोकं गमिष्यति वैकुण्ठभुवनं लोकं गमिष्यति तदिदं परं पुण्डरीकं विज्ञानघनम् तदिदं परं पुण्डरीकं विज्ञानघनम् तदिदं परं पुण्डरीकं विज्ञानघनम् अस्मात् तदिदावन्मात्रम् तस्मात् तदिदावन्मात्रम् तस्मात् तदिदावन्मात्रम् ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणम् सर्वभूतस्थमेकं नारायणम् सर्वभूतस्थमेकं नारायणम् कारणरूपमकार परब्रह्मो कारणरूपमकार परब्रह्मो कारणरूपमकार परब्रह्मो एतदथर्वशिरो योधीते एतद् अथर्वशिरो योधीते एतद् शिरो योधीते प्रातरधियानो यानो रात्रिकृतं पापं नाशयति प्रातरदीयानो रात्रिकृतं पापं नाशयति सायमधियानो दिवसकृतं पापं नाशयति सायमदीयानो दिवसकृतं पापं नाशयति सायमदीयानो दिवसकृतं पापं नाशयति आद्यन्दिनमादित्या विमुखो धियानः पञ्चपादक उपपादकात् प्रमुच्यते
पातकोपपातका आत्रमुच्यते माद्यन्दिनमादित्या विमुखो धियानात् पञ्चपादकोपपातका आत्रमुच्यते सर्ववेद पारायण पुण्यं लभते सर्ववेद पारायण पुण्यं लभते सर्ववेद पारायण पुण्यं लभते पुण्यं लभते पुण्यं लभते पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति य एवं वेद इत्युपनिषत् इत्युपनिषत् என்ன சொல்லுங்க ரெபிட்டிஷன் भूमिर्भूम्नाद्यौर्वरिणान्तरिक्षं महित्वा उपेस्तेते देव्यदितेति मन्नादमन्नाध्यायदे आयङ्गो प्रश्निरक्रमिरसनत्मातरं पुनः लोयङ्गौ प्रश्निरक्रमी दशनन् मातरं पुनः मी दशनन् मातरं पुनः दशनन्मातरं पुनः आयं पितरङ्गप्रयंसुवः त्रिगं श्रद्धा मणिराजति वाक्पातङ्गाय श्रिये प्रत्यस्य वहद्युतिः अस्य तस्य प्राणादपानत्यन्तश्चरति रोचना अस्य प्राणादपानत्यन्तश्चरति रोचना अपानत्यन्तश्चरति रोचना अपानत्यन्तश्चरति रोचना व्याख्यान्मुखीशस्सुपः यक्त्वा क्रुद्ध परोव ममन्योनायादव अरान्त्या यत्वा कृद्वः परो वपमन्युना यदवर्त्या यत्त्वा कृत्वा परो वपमन्योनायदवरत्या सुकल्पमग्ने तत्तव पुनः सोद्वी वायामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुदर्पसे आदित्या विश्वे तद्दैव वसवश्च समापन् मेदिनी देवी वसुन्धरा स्याद्वसुधा देवी वासवी ब्रह्मवर्चसा पितॄणाघ श्रोतुं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसूपरी सदने सत्यायने सीता समुद्रवती सावित्री अनो देवी मह्यङ्गी महीधरणी महोऽभ्यदिष्टाः शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रपत्नी व्यापनी सुरशरीरः वायुमती जलशयनी श्रियं धारा जासत्यन्धो परिमेदिनी श्वोपरिदत्ताङ्गाय कोपरिधत्तङ्गाय श्वोपरिदत्ताङ्गाय
वक्षोपरि दत्तङ्गाय विष्णुपत्नी महीं देवी माधवी माधवप्रिया लक्ष्मीप्रिय सखीं देवी नमाम्युच्युत नमाम्यच्युत वल्लभाम् नमाम्यच्युतवल्लभाम् ओ धनुर्धराय ओंकार ओम धनुर्धराय विद्महे धनुर्धरायै विद्महे ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यैश्च सर्वसिद्ध्यै च धीमहि ष्ठा ಇಲ್ಲ ಸದ್ಯೈ ಚ ಸಿದ್ಧ್ಯೈ ಚ ಸದ್ಯನೆ ಸಿದ್ಧ್ಯ ಅರ್ಥ ಬಂದ್ಯೋ ಧನುರ್ಧರಾಯೈ ವಿದ್ಮಹೆ ಸರ್ವ ಸಿದ್ಧಿ ಎಲ್ಲ ಸಿದ್ಧಿಗಳನ್ನು ಕೂಡ ಮತ್ತು ಸಿದ್ಧ್ಯೈ ಚ ಧೀಮಹಿ ನನಗೆ ಕೊಡು ಎಲ್ಲ ಸಿದ್ಧಿಗಳನ್ನ ಸರ್ವ ಸಿದ್ಧ್ಯೈ ಚ ಧೀಮಹಿ विद्महे सर्वसिद्ध्यै च धीमहि तन्नो प्रचोदयात् मयि देवीं विष्णुपत्नीं मजूर्यां प्रतीची मे नागं हविषा यजामः विष्णुरुक्तायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं तच्छ्रोणै स्त्रिशवा इच्छमाना पुण्यश्लोकं यजमाना कृण्वति अष्टो देव वसवः सौम्यासः चतस्रो देवी रजराक्षविष्टाः ते यज्ञं रजस परस्तात् संवत्सरेण मम मृतगम् अमृतग्ग स्वस्ति संवत्सरेण अमृतग्ग संवत्सरेण ममृतग्ग स्वस्ति संवत्सरेण अमृतग्ग संवत्सरीणम अमृतग्ग రెండు సేందాగా సంవత్సరీణ మమృతగ్గ స్వస్తి स्वस्ति पशुते विष्णवास आकृणोमि तन्मे जुषस्वशिविष्टहव्यम् वर्धन्तु त्वा यूयं पाद स्वस्तिभिः सदा नः देवी शतमूला शतांकुरा सर्वगं हरतु मे पापं दूर्वा दुःस्वप्ननाशनी अश्वक्रांते विष्णुक्रांते वसुंधरा शिरसा धारिता देवी रक्षस्व मां पदे पदे उद्धृतासि पदानेन कृष्णेन शतबाहुना धरणी लोकधारिणी पृथ्वीके हन मे पापम् यन्मया दुष्कृतं कृतं त्वया हतेन पापेन जीवामि शरदशतम् कृतिके देहि मे पुष्पिं ईश्वरं प्रतिष्ठितं त्वयि सर्वं प्रतिष्ठितम् गन्धद्वारां दुरदर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम्
नीलां देवीगं नीलां देवीगं शरणमहं प्रपद्ये सुतरसि तरसे नमः सुतरसि तरसे नमः तरसे नमः प्रणाहि ऋतवती सवितरादिपत्यैः पयस्वतीरन्तिराशानो अस्तु ध्रुवादिशां विष्णुपत्य घोरास्ये शानसहसोऽयम् घोरास्येषानः सहसो यामनोता सहसो यामनोता बृहस्पतिर्मातरिश्वोता बृहस्पतिर्मातरिश्वोता वायुः सन्दुवाना अभिनो गृणन्तु विष्णुं बोधिबोधरुणः पृथिव्या अस्येषान जगतो दीर्घ अस्येषानः जगतो विष्णुपत्नी अस्येषाना जगतो विष्णुपत्नी ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो मीरा प्रचोदयात् नमो ब्रह्मणे धारणं मे अस्त्वनिराकरणं धारयिता भूयास कर्णयो श्रुतम् ममामुष्यवोम हरिः ओम श्रीकृष्णार्पणमस्तु।